ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः येनाक्षरसमाम्नायम् अधिगम्य महेश्वर कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् ॐ नमस्ते महोदय। अस्तु, धन्यवादः। गतकक्षायां वयं समासस्य विषये अन्तिमविषयं दृष्टवन्तः। अव्ययीभावसमासः इति। तद्वारा समासः इति विषयस्य समापनम् अभवत्। So we covered everything that is in the syllabus for samasa. किञ्चित् मम आलोचना अस्ति, समासानाम् अभ्यासान् कुर्मः। अद्यापि अग्रिमसप्तद्वयं वा सप्तत्रयं वा क्रमशः सर्वैः समासैः अभ्यासान् कुर्मः। अस्तु। प्रथमः विषयः समासानां प्रभेदाः के। वदामि वा? नमस्ते। अहं वदामि महोदय। वदतु महोदय। प्रथमं तु उत्तरपदप्राधान्यसमासः तत्पुरुषः, अनन्तरं प्रधानसमासः उपपद अव्ययीभावः, अनन्तरम् प्रधानसमासः द्वन्द्वसमासः, अनन्तरम् अन्यपद प्राधान्यसमासः बहुव्रीहिः। उत्तमं। राजश्री महोदय, प्राधान्यं नाम किम्? प्राधान्यम् इत्युक्ते यत् पदं क्रियापदेन अन्वितः भवति तत् पदं प्राधान्यम् इति उच्यते। उत्तमं। कथं ज्ञातुं शक्नुमः क्रियापदयया तस्य अन्वयः अस्ति इति? एकवाक्यं रचनीयं, तद्वारा एकम् एकं पदं नीत्वा क्रियापदस्य सह तस्य अन्वयम् अस्ति वा न इति द्रष्टव्यम्। उत्तमम्। उदाहरणम् एकं वदतु। उदाहरणं नीलः मेघः। नीलः मेघः अस्ति, तत्र न नीलः मेघः शोभते। नीलमेघः शोभते। नीलमेघः शोभते। तत्र वदतु। अत्र तु महोदय नीलः शोभते इत्यपि वक्तुं शक्नुमः, परन्तु मेघः शोभते। अस्तु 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 अस्तु। एवं स्वीकरोतु। आकाशे नीलमेघः शोभते। आकाशे तत्र आकाशः शोभते वा नीलमेघः शोभते वा? नीलमेघः शोभते। तत्र अपि पूर्वपदं किं? नीलमेघः इत्यत्र नीलः। नील, उत्तरपदं मेघ। नील शोभते वा मेघ शोभते वा? मेघ इति शोभते। मेघ उत्तरपदम् अस्ति, अतः उत्तरपदार्थस्य प्राधान्यम् अस्ति इति वक्तुं शक्नुमः। उत्तरपदार्थप्राधान्यं कुत्र आगच्छति?
तत्पुरुषे। तत्पुरुषे, अतः नीलमेघः इति तत्पुरुषसमासः इति वक्तुं शक्नुमः। तत्रापि अनेकाः प्रभेदाः सन्ति। के सन्ति? तत्पुरुष समासे सामान्य तत्पुरुषः, हा, कर्मधारय, द्विगु, नै प्रभृतयः। सत्यं। पुनः सामान्यतत्पुरुषे अपि सप्तप्रभेदाः सन्ति। द्विगौ वयमेकमेव दृष्टवन्तः किल, समाहारद्विगुः इति। आमाम्। आ, आ, कर्मधारये पञ्चप्रभेदाः दृष्टवन्तः किल। विशेषणपूर्वपदकर्मधारयः, विशेषण उत्तरपदकर्मधारयः, संभावनापूर्वपद, अवधारणापूर्वपद, नै प्रभृतयः। उपमानपूर्वपद, हा, उपमानपूर्वपद, उपमान उत्तरपद, हा, हा। संभावनापूर्वपद, अवधारणापूर्वपद, मध्यमलोप। मध्यमलोपः। नै प्रभृतयः तत्पुरुषस्य प्रभेदः। अस्तु। अस्तु। अभ्यासान् द्वारा वयं नियमानां अभ्यासं कुर्मः उदाहरणद्वारा। एतत् वयं दृष्टं। मधुमती महोदय, अत्र वाक्ये समस्तपदमस्ति, तस्य विग्रहं वदतु, समासनामपि वदतु। पीताम्बरधरः। पीतम् अम्बरं पीताम्बरं। पीताम्बरं पीताम्बरं कः समासः? केवलं पीतमम्बरं पीताम्बरम् इति स्वीकुर्मः चेत् उपमान, नाट् उपमान, for adjective I forgot what is it in Sanskrit. कोऽपि स्मरति वा? पीतम् अम्बरं पीताम्बरम् अस्ति चेत् विशेषणपूर्वपद कर्मधारयः। विशेषणपूर्वपदकर्मधारयः। पीताम्बरधरः कः समासः? यः पीताम्बरं धरति सः। कुम्भकारः इति अस्ति, तस्य विग्रहं किम्? यः कुम्भं करोति। सत्यम्। अर्थरीत्या सत्यं, परन्तु शैली अस्ति। कुम्भं करोति इति कुम्भकारः। एवं रीत्या पीताम्बरधरः इत्यस्य विग्रहः कः? पीताम्बरं धरति यस्य यस्य न कुम्भं करोति पीताम्बरं धरति इति सः इति सः इति एव तादृशमेव तावदेव। कीदृशः समासः? बहुव्रीहिः। पीताम्बरधरः कृष्ण। कुम्भं करोति इति कुम्भकारः कीदृशः समासः? कर्मधारय। अन्य कोऽपि वक्तुम् इच्छति वा? उपपदसमासः। उपपदसमासः। कृपया गृहकार्यं करोतु महोदय, नो चेत् कष्टं भवति। राजश्री महोदय।
महोदय एतत् विषये मम अतः अतः एव भवतीम् अहं पृष्टम्। पीताम्बरधृतः इत्युक्ते तत्र हम्म। धृतः तत् यः धरति तस्य सूचनमस्ति वा अत्र यत् धरति, यत् वस्त्रमस्ति तस्य विषये अस्ति। पीताम्बरधृतः। हाँ, परन्तु महोदय धृतः इति तप्रत्यय तत्पुरुषे भवति किल? सर्वत्र सा एवमेव भवति इति न किल। सो अर्थम् आश्रित्य, correct? So any samasa can have multiple meanings, can have multiple vigrahas, and depending on the meaning, we have to do the vigraha and the artha, and the samasa type. So samasasya अतिमुख्य विषयमस्ति अर्थः कः इति. So what is the sandarbha in which that samastapada is being used, and what is the artha? Without that, it doesn't make sense, right? So bahuni udaharanani asmabhiः दृष्टं. लोकनाथः इत्यस्ति. तस्य अर्थः कः? तत्र द्वौ अपि भवितुम् अर्हति। लोकस्य नाथः लोकानां न, लोकस्य नाथः लोकः नाथः यस्य सः। सत्यं, लोकस्य नाथः लोकः नाथः यस्य सः. So those are two different meanings. Therefore, two different samasas. अतएव अर्थं प्राधान्यम्. महोदय क्षम्यतां, मया न अवगतं। पुनः धृतः इत्युक्ते पर्सन् हू इस् वेरिङ्ग् नास्ति वा? पर्सन् हू इस् वेरिङ्ग्, सत्यं, मया एवं न उक्तं वा? No, you said it refers to the thing. न, क्षम्यतां। यः मम दोषः, भाषया दोषः, यः धरति सः धृतः. So if it refers to the person who is wearing, then will it not be it is karmadharaya itself, isn't it? Then because if it is bahuvrihi, it will not refer directly to the person, right? सत्यं. यदि कर्मधारयः अस्ति चेत् विग्रहं किं भवति? अहं न जानामि। कर्मधारय तत्पुरुषं धृतः उत्तरपदार्थस्य प्राधान्यमस्ति. मया लिखितं तत्र पीताम्बरेण धृतः इति, परन्तु तदपि उत्तमरीत्या न आगच्छति। पीताम्बरं धृतः एवं वक्तुं शक्नुमः वा? परन्तु द्वितीय तत्पुरुषे किमपि सूत्ररूपेण एतादृशानि पदानि आगच्छन्ति चेत् एव द्वितीय तत्पुरुषस्य नियमः भवति इति अस्ति किल? सत्यं, सत्यं। परन्तु अत्र महोदय बहुव्रीहि समासस्य विग्रहं करोमि चेत् सम्यक् इति दृश्यते। बहुव्रीहौ विग्रहं किं भवति? पीताम्बरः धृतः येन सह। पीताम्बरः धृतः येन सह। येन पीताम्बरः धृतः। पीताम्बरं धृतः, पीताम्बरं धृतः। पीताम्बरं धृतं येन सह। परन्तु मया अपि एवमेव लिखितं। पीताम्बरं धृतः येन पीताम्बरं धृतः।
परन्तु एकमेव तत्र क्लिष्टः अस्ति आ, धृतः इत्युक्ते that principle directly it's referring to the person. सत्यम् इतः पूर्वं मया एतदपि मया दृष्टम् अस्ति करधृतः इति करधृतः आ, करे धृतः वा न करधृतः इत्युक्ते किम् कुत्रापि दृष्टं मया परन्तु न अर्थः कः तस्य पश्यामि। अस्तु एतत् अत्र एव स्थापयामः पुनः चिन्तयित्वा चर्चां कुर्मः भवती वदति धृतः इत्युक्ते तत्पुरुष भवेत् इति सत्यमेव पीताम्बरं धृतः इति उपपदं न भवति वा तदेव अहमपि न जानामि धृतः तत्र तव तव तु तव तु नास्ति त त अस्ति कृदन्तरूपः अस्ति पीताम्बरधृत् अस्ति चेत् पीताम्बरं धरति इति पीताम्बरधृत् वक्तुं शक्नुमः आम् धृत् अथवा धरः कुत्रापि धृत् अस्तु अहम् अत्र एव लेखिष्यामि पीताम्बरधरः परन्तु महोदय धृतपीताम्बरः इत्युक्ते बहु सुलभाय भवति पीताम्बरधृत् अस्तु अहं कमपि पृष्ट्वा वक्ष्यामि अहमपि सम्यक् न जानामि अस्तु अग्रे पश्यामः अनन्तरम् अस्य विषये पुनः चर्चां कुर्मः रोहिणी महोदय नमस्ते महोदय नमस्ते अहं न पश्यामि महोदय स्क्रीन् न दृश्यते इदानीं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः एतत् सर्वं जानीयुः अत्र रामभद्राय रामचन्द्राय रघुनाथाय पदत्रयमस्ति तस्य विग्रहं करोतु तेषां रामभद्राय भद्र इत्युक्ते किम् महोदय भद्र भद्र इत्युक्ते भद्र मङ्गलं सत्यं भद्रं कर्णेभिः शृणुयाम देवाः इत्यपि अस्ति किल मङ्गलं भद्रः इत्युक्ते मङ्गलः रामभद्रः अन्ते तस्मै इति योजयामः रामभद्रः कोऽपि प्रयत्नं कर्तुम् इच्छति वा अवधारणापूर्वकं रामः एव भद्रः वा रामः एव भद्रः सत्यं रामः एव भद्रः अत्र कोशे अस्ति
मङ्गलजनकत्वात् एवं प्रयोगमस्ति इति। रामः एव भद्रः, रामः एव मङ्गलः। कीदृशः समासः रोहिणी महोदय? एव यत्र आगच्छति? अवधारणा। सत्यम्, अवधारणा पूर्वपदकर्मधारयः। रामचन्द्रः इत्युक्ते So is it the same Ramah eva Chandraya? No. न Mm. अत्र उपमानं क्रियते Okay. Okay. रामस्य। अत्र अहं वदामि। चन्द्रः आह्लादं जनयति किल? यदि वयं चन्द्रं पश्यामः किं भवति? मनसि आह्लादम् आगच्छति। एवमेव अत्रापि रामः अपि आह्लादं मनसि जनयति। अतः रामस्य उपमा चन्द्रेण क्रियते अत्र। रामः चन्द्रः इव। रामः चन्द्रः इव। चन्द्रः इव आह्लादकत्वात् इत्यस्ति। चन्द्रः इव तस्मै। कीदृशः समासः? इव अन्ते आगच्छति। उपमान उत्तरपद। उपमान उत्तरपद। अत्र रामस्य उपमा चन्द्रेण सह क्रियते। उपमान उत्तरपद। रघुनाथः रघुनाथाय, that is अर्थः रघुवंशस्य नाथाय इति वा? आम् सत्यं, रघुकुलमस्ति, रघुवंशमस्ति, तस्य नाथः। रघुवंशस्य नाथाय, that is षष्ट्यन्तं भवति। विग्रहं किं भवति? रघूणां रघुवंशस्य रघूणां नाथः। सत्यं, षष्ठी तत्पुरुषः। रघोः नाथः इति वक्तुं न शक्नुमः किल? अत्र रघूणाम् इत्युक्ते सर्वं वंशस्य विषये अस्ति प्रसङ्गः। केवलं यदि रघोः नाथः अस्ति चेत् अर्थः भिन्नः भवति। रघुनाथः इत्युक्ते रामः इति सूचयति किल महोदय? रामः एव। So can this be बहुव्रीहि? कथं? रघुनाथः लक्ष्मणमपि सूचयति, भरतमपि सूचयति, दशरथमपि सूचयति, राममपि सूचयति किल? सत्यं, परन्तु तत्र नाथस्य एव प्राधान्यमस्ति किल? उत्तरपदं। So he is the protector of the Raghuvansha. एवं महोदय, then it will मध्यमपदलोप, रघुवंशस्य नाथः। मध्यमपदलोप। तदपि शक्यं। तत् एवमपि वक्तुं शक्नुमः। रघुवंशस्य नाथः, रघूणां। Ramah is also the name Raghu. Cannot be called Raghu kila? So Raghu eva natha. No, not like that. So Raghu is also a king, correct? On his name only that whole Vamsha name is also said. Raghukulam, Raghuvamsham iti. So here Raghu doesn't refer to that particular king Raghu.
सो ओके रघुवंशस्य नाथः। आम् आं महोदय। अत्र एकम् अन्यं विषयमस्ति, सीतायाः पतये। अत्र समासं कर्तुं शक्नुमः वा? किञ्चित् सीतापति अपवादरूपेण आगच्छति तत्र। यत्र सीता नित्यसमासः अस्ति तत्र समासः कर्तव्यम्, अन्यत्र सर्वत्र समासः विकल्पेन एव। यदि वयं समासं कर्तुम् इच्छामः चेत् किं भवति? कर्तुं शक्नुमः वा? सीतापते नमः। सीतापते सीतापतये नमः। कीदृशः समासः? सीतायाः पतिः षष्ट्यन्तं बहुव्रीहि। न न न, षष्ठी तत्पुरुषये। वै षष्ठी बहुव्रीहि। पतिः, सीतापतिः। सीतापति refers to Rama किल महोदय? So the entire shloka is talking about Rama only. सीतायाः पतये नमः इत्युक्ते किं? रामाय नमः एव किल? रामाय नमः। सो सीतायाः पतये इत्युक्ते सीतापतये नमः, सीतायाः पतिः, तस्मै, षष्ठी तत्पुरुषः। अग्रे महोदय वदतु। रघुनाथः रामः, रघुनन्दनः तदपि अपि तदपि रामः। आमां, तत्र विग्रहं किं भवति? रघुवंशस्य नन्दनः। यदि रघुवंशस्य अथवा रघूनां नन्दनः। Ramnath Mahodaya was saying, na, it can refer to Lakshmana. It can, that is more appropriate in Raghunandana than Raghunatha. So technically yes, but normally we also have to take the convention. So when people say Raghunandana or Raghunatha, they are referring to Rama. Only to Rama. If without any other sandarbha. सो यदि श्लोकः अस्ति तत्र लक्ष्मणस्य विषये प्रसङ्गः अस्ति, तत्र रघुनाथः इति उच्यते, तदपि साधुः एव, परन्तु साधारणतया विना किमपि अन्यं प्रसङ्गम् आश्रित्य रघुनाथः इति अस्ति चेत् रामः एव, रघुनन्दनः अपि रामः। एकस्मिन् नाटके मया पठितं महोदय, सर्वस्य एकैकस्य पत्नी तं रघुनाथ एव वदति। ऊर्मिला वा, श्रुतकीर्ति वा, माण्डवी वा, भरतं वा, शत्रुघ्नं वा, लक्ष्मणं वा, रघुनाथ इति वदति, सीतां विहाय। सीतां विहाय सत्यं। तत्र तस्मिन् सन्दर्भे रघुनाथः सन्दर्भम् आश्रित्य श्रुतकीर्तेः पतिः वा अन्य कोऽपि कस्यापि पतिः वा वक्तुं शक्नुमः। यदि किमपि अन्यं सन्दर्भं नास्ति चेत् साधारणतया रघुनन्दनः, रघुनाथः रामस्य विषये एव अस्ति। So that is why we said in the first class, some knowledge of the epics is also expected. अग्रे महोदय, प्रश्नः तत्र रघुनाथः मध्यमपदलोपी समासे न भवितुम् अर्हति किल? रघुवंशस्य नाथः यद्यपि वयं वदामः, तत्र शाकप्रियपार्थिवः इति एव स्वीकुर्मश्चेत् शाकपार्थिवः इति, शाकप्रियः पार्थिवः इति वयं वदामः, परन्तु तत्र वंशस्य इति आगच्छति तत्र षष्ट्यन्तरूपेण। तद् कथं मध्यमपदलोपेः तद् न वक्तुं, तत्रापि
भवतः स्लैड् मध्ये अस्ति तत्र देवपूजकः ब्राह्मणः हा तत्र कदापि षष्ट्यन्तपदं न दृश्यते एव। ओ मध्यमपदः सर्वत्र प्रथमाविभक्तौ एव वा? तद् अहं न जानामि, परन्तु विग्रहवाक्ये हा शाकस्य प्रियः इति न आगच्छति। शाकप्रियः पार्थिवः, शाकपार्थिवः तादृशमेव। परन्तु शाकप्रियः इत्युक्ते किं? शाकस्य प्रियः एव किल? सत्यं, परन्तु शाकप्रियः पार्थिवः तत्र प्रियपदस्य लोपः भवति। अत्र ओ शाकप्रियस्य रघुवंश पार्थिवः एवं नास्ति। न, परन्तु अहं रघुवंशनाथः परन्तु तत् एकमेव समस्तपदं भवति तत्र। रघुवंशनाथः इत्युक्ते तदपि एकमेव पदं भवति, तत्र विग्रहवाक्यरूपेण न भवति। शाकप्रियपार्थिवः तथा एव रघुवंशनाथः, रघुवंशस्य शाकस्य रघुवंशनाथः रघुवंशनाथः शाकप्रियः पार्थिवः। रघुवंशः नाथः इति सम्यक् नास्ति किल? तत्र पूर्वपद उत्तरपदयोर्मध्ये सम्बन्धः न दृश्यते तत्र किल? देवपूजकः ब्राह्मणः, देवब्राह्मणः, तत्र पूजकः इत्यस्मिन् पदे तयोर्सम्बन्धः आगच्छति। पूजकः ब्राह्मणः। तयोर्मध्ये महोदय देवब्राह्मणः, देवपूजकः ब्राह्मणः, अनन्तरं शाकपार्थिवः, शाकप्रियः पार्थिवः। तत्र विग्रहवाक्ये यद्यपि अन्यपदम् आगच्छति तत् पदं द्वयोर्पदयोर्मध्ये सम्बन्धं सूचयति, परन्तु रघुवंशनाथः इति एकमेव पदं भवति चेत् वरं, परन्तु तत् समस्तपदरूपे विग्रहवाक्यरूपेण तत् लिखितुं न शक्नुमः किल? रघुवंशनाथः इति तत्र सम्बन्धः एव न दृश्यते किल? रघुवंशस्य नाथः इत्येव साधु। सो सत्यं सत्यं। सो तत्र षष्ठी तत्पुरुष एव भवति। रघोः वंशः रघुवंशः, रघुवंशस्य नाथः रघुवंशनाथः। So that cannot be reduced to Raghunathah. So it would be Raghuvanshanatha eva, kila? Raghuvanshanatha. सत्यं, धन्यवादः महोदय। धन्यवादः। रामु महोदय। महोदय, सीतापतिः, सीतायाः पतिः सीतापतये नमः। तत्र सीतापतिः रामं सूचयति, परन्तु अन्यपदस्य प्राधान्यमस्ति तत्र सीतापतिः। अत्र कथं? पतिः एव किल? Pati is directly referring to Rama. So Uttarapadartha pradhan. Astu. Ramu Mahoday. Gopalaha Pidakshiram Vatsam Badnati. Pidakshiram. यः वत्सः क्षीरं पीतं बध्नाति। सत्यं। सो सत्यं अर्थरूपेण सत्यमेव, केवलं यदि पीतक्षीरमिति स्वीकुर्मः चेत् तस्य अर्थः कः और तस्य विग्रहः कः? आङ्ग्लभाषया वदतु।
पीतक्षीरम् इत्युक्ते किम्? One who has drunk the milk. सत्यम्. अत्र पीत, are we talking about pita or are we talking about kshira? We are talking about Shriram. Are we? No. Anglabhashaya kim? Are we talking about the drunken state or are we talking about the milk or something else? We are talking about the drunken state. एवं वा? आङ्ग्लभाषया One who has drunk the milk. So it's not talking about drunkenness or the milk. It is talking about one. Dvanda samasa. No. Something else, somebody else. It is the one who drank milk. Milk. Ama. So bahuvrihi samasaha. Bahuvrihi. So vigraham kim bhavati? Pita Kshiram. Pitam Kshiram. सत्यं पीतं क्षीरं यः येन सह the milk that was drunk by somebody. सत्यम्, उत्तमं, तं. So तृतीयार्थ समानाधिकरण बहुव्रीहि. धन्यवादः. रामनारायण. उपग्रामम् अरण्यम् अस्ति. ग्रामस्य समीपे उपग्रामम्. कीदृशः समासः? ग्रामस्य समीपे तं ग्रामस्य समीपे अव्ययीभावः. सत्यम्. अत्र विग्रहः कीदृशः विग्रहः? विग्रहे प्रभेदद्वयमस्ति किल? अस्वपदविग्रहः. अस्वपदविग्रहः. यत्र अस्वपदविग्रहः अस्ति तत्र समासस्य नियमः कः? मया न ज्ञातं महोदय. गतसप्ताहे वयं अस्माभिः दृष्टं, कोऽपि स्मरति वा? नित्यं कर्तव्यम्. अत्र समासं नित्यं कर्तव्यं. किमर्थम्? पूर्वपदस्य स्वतन्त्रेण अर्थः न भवति. पूर्वपदम् उप इति उपसर्गः. उप इति पदस्य स्वतन्त्रेण अर्थं न वक्तुं शक्नुमः. वाक्ये अपि तस्य रचनां कर्तुं न शक्नुमः. So if you want to use upa in the sense of samipyam with gramam, we have to do the samasa. Atah nitya samasah. अन्यत्र पीतक्षीरं येन सह इति नित्यसमासः न विकल्पसमासः. मधुमती महोदय. एकः प्रश्नः अस्ति. कृष्णस्य समीपम् इति विग्रहवाक्यम् अस्ति. समीपं समीपे द्वौ अपि दृष्टं मया. द्वौ अपि साधु एव वा? सो ग्रामस्य समीपे अरण्यमस्ति. सत्यमेव किल? ग्रामस्य समीपम् अरण्यं ग्रामस्य समीपम् अस्ति. तदपि सत्यमेव किल? मधुमती महोदय. यथा देशं सेवकः सर्वदा यथा देशं कार्यं करोति. यथा देशं is the meaning yada uchitam, is that the meaning? It's yatha uchitam desham. Can you hear me? एवं नास्ति अर्थः.
कोऽपि स्मरति वा पूर्वस्मिन् वर्गे अस्माभिः कृतं? तेषाम् अनतिक्रम्य अस्वपदविग्रहः अस्ति अश्वपदविग्रहः। यथा यथा सो विग्रहं किं भवति? वाट् इस् द विग्रह? अनतिक्रम्य यथा देशम् देशम् अनतिक्रम्य। अनतिक्रम्य कीदृशः समासः? तदपि अव्ययीभावः। अव्ययीभावः। अस्वपदविग्रहः सत्यम्, अस्वपदविग्रहः सत्यम्। किमर्थम्? यथा वदतु। अनयति यथा we use it like yatha is the yatha aswapada vigraha asti sadarth but why? किमर्थम्? anati kramaya अनतिक्रम्य इति पदघटके न दृश्यते. So whatever is the component of the Samastapada, Anatikramya is not seen as one of the components. It's not the Purvapada, it's not the Uttarapada. Same way, Upagramam, Gramasya Samipe or Samipam. So the Samipa is not seen in the Purvapada or the Uttarapada. We are bringing in something else to convey to give the meaning to the Samastapada. So, Ataha Aswapada Vigraha. Uttamam. Rajashri Mah. एषः प्रश्नातीतः विषयः। एषः प्रश्नातीतः। तत्र पूर्वपदं किम्, उत्तरपदं किम्? प्रश्नातीतः। अतीतपद आगच्छति। तत्पुरुष समास। तत्पुरुष अतीत द्वितीय तत्पुरुष इति। प्रश्नम् अतीत। एषः प्रश्नम् अतीतं विषयः। प्रश्नम् अतीतः, अतीतं न अतीतः एव। प्रश्नम् अतीतः। सो तत्पुरुषे समस्तपदस्य लिङ्गं वचनं कथं निर्देष्टुं शक्नुमः? कस्य उपरि तस्य आधारं भवति? उत्तरपदस्य। उत्तरपदस्य। यदि उत्तरपदं स्त्रीलिङ्गमस्ति चेत् समस्तपदं स्त्रीलिङ्गं, बहुवचनमस्ति चेत् समस्तपदमपि बहुवचनं। तदनन्तरं रोहिणी महोदय। महर्ष्यः अरण्येषु निवसन्ति स्म। पुनः पठतु प्रथमं पदं। महर्षयः अरण्येषु निवसन्ति स्म। महान् ऋषयः। उत्तमं। महान् ऋषयः। महान् ऋषयः इट् इस् विशेषणपूर्वपद तत्पुरुष। विशेषणपूर्वपद कर्मधारयः। ऋषयः अस्ति बहुवचने, अतः महान्तः ऋषयः। विशेषणमस्ति किल, अतः एतदपि बहुवचने भवति। सो अत्र महत् शब्दस्य नियमः कः? एकं वयं दृष्टवन्तः। यत्र यत्र पूर्वपदे महत् शब्दः गच्छति
is nakara lopaha. समर्थपदे नकारस्य लोपः भवति अतः महान् ऋषयः नास्ति पुल्लिङ्गरूपे विस्मरति महोदय कोऽपि स्मरति वा आत्वं तकारस्य लोपः आत्वं भवति आत्वं नकारस्य लोपः अस्ति तकारस्य न नकारस्य आत्वं कुत्र आत्वं महत् तत्र हकारस्य आत्वं भवति महा इति भवति स्त्रीलिङ्गे किं भवति तत्रापि तदेव भवति महती नदी इत्यस्य महानदी महाराणी महती राणी महाराणी महत्यः नद्यः किं भवति महानदी महानद्यः भारतदेशे बहु महानद्यः सन्ति सो तत्पुरुषः अस्ति अतः महानद्यः महत्यः नद्यः महानद्यः they have to match शारदा महोदय हरिण नेत्रा सा सुंदरी अस्ति हरिण नेत्रा हरिणीव नेत्रा हरिणी इव नेत्रेण हरिणी इव नेत्रे न एवं न किमस्ति तत् गजाननः तत्र किं भवति यज्ञाः इव आनन् एवं वा सो गजम् इव आननः इत्युक्ते किं his face is like that of an elephant satyam va evam va is it like an elephant or is it like the face of an elephant like the face of an elephant same way harina netra or her eyes netram harin like the eyes of a deer like the eyes of a deer not like a deer her eyes are not like a deer her eyes are like the eyes of the deer deer किं भवति विग्रहं नेत्राणि नेत्रे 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 हरिणस्य नेत्रे नेत्रे इव नेत्रे इव are we ekam pashyatu are we talking about the harina are we talking about netra or are we talking about somebody else नेत्रा are we talking about netra vakyasya arthah ka न हरिणस्य नेत्र इव सुन्दरी सुन्दर्याः we are talking about नेत्रे बहुव्रीहि bahuvrihi we are talking about sundari some stree so बहुव्रीहि harinasya netre हरिणस्य
तदनन्तरं किम्? तत्शब्दं तद् and yad correct. यौ आङ्ग्लभाषया किं भवति? which whose eyes are like the deer's eye. She whose eyes are like the eyes of the deer. Satyam. He who has the eyes like a deer. No, not like deer. Like the eyes of the deer. Like the eyes of a deer. संस्कृते किं? Yeah. Yes. My. Yes. यस्याः नेत्रे हरिणस्य नेत्रे इव उत्तमम् हरिणस्य नेत्रे इव नेत्रे यस्याः सा शैली अस्ति. बट what you said is also correct. यस्याः नेत्रे हरिणस्य नेत्रे इव सा. सत्यं. both are correct. उपमानपूर्वक बहुव्रीहि. उत्तमम्. प्रशांत महोदय. महोदय, नवरात्रे जनाः सरस्वत्याः पूजां कुर्वन्ति. जनाः नवम रात्रः तस्मिन्. तस्मिन् इज करेक्ट. साधारणतया यदि पूर्वपदे संख्या दृश्यते किं भवेत्? No, let Prashant Mahodaya answer. द्विगु like. What type of द्विगु? संख्या वाचक. यदि पूर्वपदे संख्या अस्ति साधारणतया सर्वत्र न शॉर्ट हैंड रूल ऑफ थम इति वदामः किल. न स्मरामि महोदय. कोऽपि स्मरति वा? नवानां रात्राणां समाहारः. कीदृश? समाहारद्वन्द्वः. द्विगु समासः. समाहार द्विगु समासः. मधुमती महोदय, द्विगु और द्वन्द्व? द्वन्द्व इज उभय पद प्राधान्य. नवानां रात्रीणां समाहारः. समाहार द्विगुः. अस्तु. एवमेव अग्रिमसप्ताहे अपि अभ्यासं कुर्मः. कृपया गृहकार्याणि कुर्वन्तु. or at least revise all the samasas once. अस्तु. अग्रे क्षम्यतां, पुनः पीताम्बरधृतः तस्मिन् विषये अन्तिमे चर्चा कुर्मः वा? अग्रिमसप्ताहे चर्चां कुर्मः. अहं मम ज्येष्ठारं पृच्छामि ते किं वदन्ति इत्यपि पृष्ट्वा वयं चर्चां कुर्मः. अस्तु. अग्रिमश्लोकः अस्ति रघुवंशस्य. पूर्वस्मिन् श्लोके वयं किं दृष्टवन्तः? कोऽपि स्मरति वा? 30तमश्लोके किम् अभवत्? नन्दिन्याः किम् अभवत्? सिंहः नन्दिन्याः
गृहीतवती ग्रहणं करोति सत्यं। ग्रहणं तदा किं दिलीपः किं करोति? चापः तुणीरात् उत्थायति चापं वा बाणं वा? बाणं चापम् इत्युक्ते धनुः किल? तूणीरात् बाणम् उद्धर्तुम् इच्छति। तदा किं भवति? तदा बाणं स्थगितः तस्य हस्तस्य स्थगनं भवति। किमर्थं स्थगनं भवति इति दिलीपस्य मनसि आश्चर्यभावम् आगच्छति। तदनन्तरं किं भवति इति अद्यतन श्लोके पश्यामः। राजश्री महोदय कृपया पठतु। रघुवंशं 33 द्वितीयसर्गस्य 33तमः श्लोकः। कमार्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः। एतत् पदं मिलित्वा पठतु। विस्माययन् विस्मितमात्मवृत्तौ। विस्मितम् आत्मवृत्तौ। आत्मवृत्तौ न आत्मवृत्तौ। द्वितीयपदम् एकवारं पठतु। श्रूयते वा? आम् महोदय। द्वितीयं पदम् एकवारं पठतु। निगृहीत धेनुर्मनुष्यवाचा। सर्वं श्लोकम् एकवारं पठतु। तमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितम् आत्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः। उत्तमं। तमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितम् आत्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः। पदविच्छेदं करोतु। तम् आर्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं एकमेव पदं विस्माययन् विस्माययन् सत्यमेव तावदेव विस्माययन् विस्मितम् आत्मवृत्तौ विस्माययन् विस्मित आत्मवृत्तौ विस्माययन् विस्मितम् आत्मवृत्तौ पदत्रयम् सिंहोरुसत्वम् एकमेव पदं सिंह उरु सत्वम् सिंह उरुसत्वं निजगाद सिंहः। उत्तमम्। अत्र सामान्य अर्थः अस्ति यदा दिलीपः बाणं तूणीरात् उद्धर्तुं गच्छति हस्तं तस्य हस्तस्य स्थगनं भवति। तत् दृष्ट्वा तस्य मनसि आश्चर्यम् उद्भवति। किमर्थं मम हस्तम् अहं न उपयोक्तुं शक्नुमः इति।
तस्मिन् एव समये सिंहः सिंहः अत्र अस्ति मनुष्यवाचा मनुष्यभाषया निजगाद निजगाद इत्युक्ते कोऽपि जानाति वा? नूतनं पदमस्ति उक्तवान् इति। Has said. सत्यम् उक्तवान् अभाषत। That's a Sanskrit song, Sanskrit Carnatic music. Nijagadasa, Nandani. अस्तु अनन्तरं लिङ्क् प्रेषयतु महोदय। सो तदा तस्मिन् समये सिंहः मनुष्यभाषया भाषणं करोति। एवं सामान्य अर्थः। पठतु महोदय। सामान्यार्थः यदा दिलीपः तूणीरात् बाणम् उद्धर्तुम् उद्धृतः तदा तस्य हस्तः स्थगितः। अनेन सः विस्मितः इतोपि आश्चर्यं जनयन्। तदा सिंहः मनुष्यभाषया अकथयत्। अवगतं वा? आम् महोदय। सर्वेभ्यः अवगतं वा सामान्यार्थम्? अस्तु। पदविच्छेदम् एवमस्ति। तम् आर्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितम् आत्मवृत्तौ सिंह उरु सत्वं सिंहोरुसत्वं निजगाद सिंहः। सन्धि विच्छेदं तम् आर्यगृह्यं तत्र नास्ति। तम् आर्यगृह्यम् अत्र अनुस्वार अस्ति। अनुस्वारसन्धि। निगृहीतधेनुः तत्र विसर्गरेफादेश। निगृहीतधेनुः मनुष्यवाचा वाचा मनुवंशकेतुं विस्माययन् विस्मित तत्र नास्ति। विस्मितम् आत्मवृत्तौ तत्र नास्ति। सिंहोरु तत्र गुणसन्धि अस्ति। सिंहोरु सत्वं निजगाद सिंहः। अत्रापि अनुस्वार अस्ति। सत्वं निजगाद। गुणसन्धि अनुस्वारसन्धि द्वयं विसर्गस्य रेफः। सुलभमेव। तम् ओके तम् अत्र सिंहः तं निजगाद। सिंहः तम् उक्तवान्। अत्र तं कस्य विषये अस्ति? दिलीपम्। दिलीपस्य विषये अस्ति। दिलीपम् आर्यगृह्यम् आर्यगृह्यं थ प्रत्यय आर्यगृह्य शब्द आर्यगृह्यं त वा? किमर्थं त? ल्यप् गृहीत इत्युक्ते त ल्यबन्तं गृह्यं ल्यबन्तम्। आर्यगृह्यं तम् आर्यगृह्यं गृहधातु आर्य इति आर्येण गृहीतम्। समासः अस्ति। अस्ति सत्यम्। अत्र सत्यम्। if you take the literal meaning, that's how it is. अत्र अर्थः अस्ति यः आर्य इत्युक्ते किम्? अत्र दिलीपः न साधारणतया आर्य इत्युक्ते किम्? महोदय सज्जना महोदय पूजनीयः इत्यर्थः। यः सज्जनानां समीपे अस्ति सज्जनैः तस्य ग्रहणं गृहीतं भवति। So he who is in the company of Arya.
सो एवम् अर्थम् अस्ति अत्र किञ्चित् कठिनमस्ति परन्तु एवम् अर्थम् अस्ति सज्जनपक्षम् इति दीयते. So he who is in the company of Sajjanas and who, because he is in their company, he is partial to them. Evam artham agacchati. It's not straightforward. Ata eva ahamemeva uktavam. अस्तु Ah, आर्यगृह्यम् आर्यगृह्यः आर्यगृह्यः शब्दः grah. निगृहीतधेनुः तम् आर्यगृह्यं निगृहीतधेनुः निगृहीत उकारान्त निगृहीतधेनु शब्द प्रथमा एकवचनं कस्य विषये अस्ति? निगृहीतधेनुः नन्दिन्याः विषये. नन्दिन्याः विषये अस्ति वा? अत्र निजगाद इति क्रियापदम् अस्ति इति मया उक्तं किल, उक्तवान् इत्यर्थः. सिंहः निजगाद कर्तृपदं सिंहः. ओ निगृहीतधेनुः सिंहः. ओ सिंहस्य पीत किम् अस्ति प्रतिबद्धवत्सः. पीतप्रतिबद्धवत्साम् एवं रीत्या अस्ति अत्र. ओ अच्छा, तद् सिंहस्य विशेषणमस्ति. सिंहस्य विशेषणमस्ति. सिंहं किं कृतवान्? धेनुं निगृहीतं गृहीतवान्. अतः अर्थः किं भवेत्? सिंहः, तत्र सिंहस्य विशेषणमस्ति तत्. समस्तपदस्य अर्थं किं भवेत्? निगृहीतधेनुः अर्थं यत् सिंहं धेनुं गृहीतवान् तत्. यत् न सिंहः पुल्लिङ्गमस्ति. यः सिंहः यः सिंहः धेनुं गृहीतवान् सः. उत्तमम्. उकारान्त, अत्र उकारान्त अहम् अनन्तरं शुद्धीकरोमि. निग्रह धातोः तप्रत्ययान्तरूपं येन धेनुः निगृहीता. He by whom the dhenu was captured. ग्रस्तधेनुः ग्रस्तगोः. एवं रीत्या ग्रस्तधेनुः अपि येन धेनुः ग्रस्ता क्षम्यताम्. अवगतम्? आम् महोदय. सर्वेभ्यः अवगतं वा एतत्? She by whom he who has captured the captured Nandini. Evam artha. That Simha which has captured the cow. Manushya vacha वाक् शब्दः ककारान्त पुल्लिङ्ग मनुष्य वाक् शब्दः तृतीया एकवचनम्. अर्थः कः? मनुष्य वाचा इत्युक्ते मनुष्य भाषया इति स्वीकुर्मः. मनुष्यभाष्य. वाच् इति प्रातिपदिकं. ककारान्त न, वाच् चकार. अस्तु अस्तु, चकारान्त वाच्. मनुवंशकेतुं. मनुवंश इत्यस्य अर्थं न
जानामि महोदय। केतु इत्युक्ते किम्? केतु इत्युक्ते सर्पं वा? न। नवग्रहाणाम् एकः ग्रहः सत्यं। केतु पताकः इत्यर्थः। फ्लैग। ओ मनुवंशस्य केतुः किं भवति? इस् द फ्लैग इत्युक्ते लिटरली फ्लैग भवति वा सः? अत्र कस्य विषये अस्ति एतत् पदम्? दिलीपस्य। सो दिलीपः मनुवंशस्य केतुः इत्युक्ते किम्? फ्लैग बेरर। फ्लैग बेरर। केतु इति केवलं फ्लैग पताकः इत्यर्थं न स्वीकर्तव्यम्। श्रेष्ठः इति अर्थः आगच्छति किल? अस्तु। मनुवंशश्रेष्ठः, मनुकुलश्रेष्ठः। अत्र प्रश्नः अस्ति, किमर्थं मनुवंश इति कविना उपयुज्यते, रघुवंशस्य इति किमर्थं न सः उक्तवान् अत्र? मनुतः यत् वंशम् आरभ्यते वा? कः मनुः? रामस्य पूर्वजः इक्ष्वाकुमनुः, तस्य वैवस्वतमनुः। वैवस्वतमनुः, सत्यम्। अत्र रघुवंशकेतुः इत्यपि उपयोक्तुं शक्नुमः किल? किमर्थं सः मनुवंश इति उपयुज्यते तेन? सः धर्मशास्त्रं लिखितवान्। धर्म मनुधर्मशास्त्रं। Satyam, all that is fine, but why not? Why did he use this and not the other? Why not use Raghuvamsha? Normally we see Raghuvamsha, Rama and all that, right? From the time of Manu itself is the best. Evam chintayatu, so and so Vamshaja. When will we use that? पुनः वदतु महोदय कृपया। Raghuvamsha. So Raghoho Vamshaha. So when will we use so and so's Vamsha? यथा सः प्रायः अत्यधिकं प्रसिद्धः, अत्यधिकं धार्मिकः इति अस्ति चेत् तस्य नाम्ना वंशस्य नाम भवति। इत्युक्ते किं? तस्यापि जननम् अभवत् इति। सो दिलीपस्य पुत्रः कः? रघु। So because Dilipa is Raghu's father, we cannot say Raghu was not yet born. Oh, so we cannot say Raghuvamsha. Dilipa, for Dilipa we cannot say Raghuvamshaja. We cannot say that. Vismayayan कीदृशं पदमस्ति? विस्माययन् शत्रु। विस्मयति विस्माययन्। निच् अस्ति वा? सत्यं, निजन्तमपि अस्ति। सत्यं, विस्मयति विस्मायति। विस्मायति इत्युक्ते आश्चर्यं भवति। आश्चर्यं जनयति। आश्चर्यं जनयति। आश्चर्यं जनयति। पचति पाचयति। So he generates आश्चर्यम् in somebody else इत्यर्थः। शत्रु प्रत्ययः निजन्तं। विस्माययन् विस्माययत् शब्द सकारान्त पुल्लिंग विस्माययत् प्रथमा एकवचनं। कस्य विषये अस्ति? विस्माययन् सिंहस्य। सिंहः दिलीपस्य मनसि विस्मयं जनयति। सत्यं। तकारान्तः विस्माययत् शब्दस्य निजन्तं शत्रु प्रत्ययः अपि अस्ति। आश्चर्यचकितं कुर्वन्
आश्चर्यं जनयन् विस्मितं विस्मितं विस्मित शब्द अकारान्त पुल्लिंग विस्मित शब्द द्वितीय मन्ये विस्मितं तं विस्मितं दिलीपं कं विस्मितं दिलीपम् इट्स रेफरिंग टू दिलीप अर्थः कः आश्चर्य यः आश्चर्यं यस्मिन् आश्चर्यम् अभवत् सत्यम् आश्चर्यचकितम् आत्मवृत्तौ आत्मवृत्तौ वृत्ति इकारान्त स्त्रीलिंग आत्मवृत्ति शब्दः सप्तमी एकवचनम् आत्मवृत्तौ आत्मवृत्तौ अत्र कः सूचयति इति अत्र अहं वदामि आत्मवृत्तौ विस्मितं यदा दिलीपः आत्मवृत्तौ विस्मितम् अस्ति तस्मिन् समये तं विस्मययन् सिंहः निजगाद आत्मवृत्तौ विस्मितम् so at the time when he was surprised within himself किमर्थं सः विस्मितम् अभवत् मम हस्तं किमर्थं स्थगितं मम हस्तस्य स्थगनं किमर्थं भवति इति सः चिन्तयति सो आत्मवृत्तौ सः विस्मितं भवति तस्मिन्नेव समये तं दिलीपम् इतोपि विस्मयं तस्य मनसि जनयन् सिंहः उक्तवान् मनुष्यभाषया उक्तवान् सिंहः साधारणतया मनुष्यभाषया न वदति किल so at the same time that Dilipa was struggling to find out why his hand was frozen to create even more आश्चर्यम् in his manas Simha spoke in human language एवम् अर्थः अत्र आत्मवृत्तौ विस्मितम् इति स्वीकर्तव्यम् अर्थं वदतु आत्मवृत्तौ आत्मा चेतसि स्वस्य चेतसि यदा सः मनसि चेतसि चिन्तनं करोति स्म सो एवम् अर्थः स्ववृत्तौ स्वस्थितौ बाहुप्रतिष्ठम्भे इति व्योमा संस्थायाः कोर्स मध्ये अस्ति so he was still shocked because bahu pratishthamba means stambhanam so his hand was frozen at that time so that was going on through his mind evam arthah avagatam सर्वेभ्यः अवगतं वा सिंह उरुसत्वं सिंहोरुसत्वं सत्वः अकारान्त पुल्लिंग सिंहोरुसत्व शब्द द्वितीय एकवचन कस्य विषये अस्ति सिंह ऊरुसत्वं नन्दिन्याः वा सत्वं सत्वम् इत्युक्ते आर्यगृह्यं मनुवंशकेतुं विस्मितं दिलीपस्य विषये एतदपि दिलीपस्य विशेषणमस्ति उरु इत्युक्ते
ऊरु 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 इत्युक्ते न जानामि महोदय ऊरु इत्युक्ते Uru is, I think, huge or more or something like that. महा उरसि इत्युक्ते वक्षस्थलं. No, that is Uru. No, that is Uru Gandha. is thighs, yeah. No, this is Uru is huge, I think. Huge or large or powerful or something like that. महान् बृहत् इत्यर्थः सत्वं सत्वम् इत्युक्ते एकः अर्थः मृगः one animal एकः अर्थः सत्त्वजना सत्त्वगुणं सात्विकं दट् इस् सात्विका हिंदी भाषायाम् अस्ति किल सत्ता सत्ता उच्यते Energetic or powerful again. Same meaning, I think. Uru and something. भवती संस्कृते वक्तुं प्रयत्नं करोतु कृपया Madhya. हिंदी भाषया सत्ता इति अस्ति किल सत्ता जानाति वा अस्तित्वम् अस्तित्वं सत्ता किम् अस्ति प्रशान्त महोदय सत्ता शक्ति राजा की सत्ता like शक्ति kingdom, you can say like his kingdom, yeah, where he rules, like this satta. बलं Balam, Shakti. शक्ति No, it's not satta is not shakti, but in one like during his reign or like मेरी सत्ता में ऐसा नहीं हो सकता. Like where the king is ruling, there like in that sense it is used. प्रायः हिंदी भाषायां भिन्नम् अर्थम् अस्ति अत्र सत्वम् इत्युक्ते बलं शक्तिः इति उरु महाबलं महान् बलं महाबलं सिंह उरु सत्वम् इत्युक्ते Oh, like a simha. बलं like a simha. यथा सिंहस्य महान् महाबलम् अस्ति तादृशमेव दिलीपस्यापि महाबलम् अस्ति सिंहोरु सत्वम् Like, could it be like where he like the animals, they have their own territory. It is not where he takes the control. No. Is it Prayah satta, I should not have used it. I thought satta in Hindi also means balam. Atra sattvam ityukte balam eva. So he whose strength is like that of a simha. Evam artha. Uru ityukte mahat, sattvam ityukte balam, uru sattvam mahabalam. महत् बलं महाबलं कीदृशः समासः विशेषणपूर्वपदकर्मधारय अत्रापि पश्यन्तु महत् इत्यस्य महा आत्वम् आगच्छति महाबलं उरुसत्वः यस्य महाबलमस्ति सः उरुसत्वः आहत्य सिंहोरुसत्वः इत्युक्ते यस्य सिंह इव महाबलम् अस्ति इत्यर्थः तम् अवगतम् आम् महोदय सर्वेभ्यः अवगतं प्रशान्त महोदय आं महोदय परन्तु अत्र महाबलं महा त्रिषु लिङ्गेषु अस्ति सर्वत्र समस्तपदे महा आगच्छति आं महोदय सत्यं त्रिषु लिङ्गेषु अपि महा एव महत् नपुंसकलिङ्गं समस्तपदे महा भवति महती नदी महानदी एव महानदी आं महोदय So forget I said satta, it was my misunderstanding of Hindi. So sattvam is balam. सिंह बलम इत्यपि वक्तुं शक्नुमः सिंहः इव बलं यस्य निजगाद लिट्लकारम् अस्ति परन्तु धातुः किम् इति न जानामि गद इति धातुः नूतनं पदमस्ति
उक्तवान् अवदत्। अस्तु। सिंहः जानीमः। अस्तु, समासानां विषये पश्यामः। आर्यगृह्यं प्रथमं समासम्। आर्येण न आर्येण गृह्यं वा? आर्याणां गृह्यम्। आर्याणां गृह्यम्। अस्तु, षष्ठी। षष्टि। आर्याणां गृह्यम्। अस्तु। अर्थं वयम् अत्र दृष्टवन्तः किल। सज्जनपक्षं, सज्जनानां पक्षे यः अस्ति। निगृहीतधेनुः। निगृहीतः धेनुः येन सह। निगृहीतः वा धेनुः। निगृहीता धेनुः यस्य सह। कीदृशः समासः? षष्ट्यर्थ समानाधिकरण बहुव्रीहि। न न न, पुनः विग्रहं वदतु। निगृहीता धेनुः यस्य सह। यस्य वा? येन सह। येन धेनुः निगृहीता। तृतीयार्थ समानाधिकरण बहुव्रीहि। मनुवंशके मनुष्यवाचा। मनुष्यवाचा मनुष्यस्य वाचा मनुष्याणां वाचा मनुष्याणां वाक्। वाचा न वाक्। वाक् तया। तया तृतीया विभक्ति किल, वाचा इति तृतीया विभक्ति एकवचनम्, अतः मनुष्याणां वाक् तया। षष्ठी तत्पुरुष। मनुवंशकेतुं। मनुवंशकेतु प्रथमं मनुवंश इति करोतु। मनुवंश इति प्रथमं करोतु। मनुवंशस्य केतुः एवमपि कर्तुं शक्नुमः। मनुवंशस्य केतुः मनुवंशकेतुः तं सत्यं। मनुवंशः मनोः वंशः मनुवंशः। सत्यं। मनोः वंशः मनुवंशः, मनुवंशस्य केतुः तं। सो अत्रापि यदि अत्र पदत्रयमस्ति, मनु वंश केतु। So we can do manuvamshasya ketuhu tam first, or do two at a time. Manuho vamshaha manuvamshaha and then manuvamshasya ketuhu. As long as we understand the artha, doing either way is fine. Atma vrittau. आत्मा वृत्तौ आत्मनः वृत्तः आत्मनः वृत्तिः तौ तस् वृत्तिः तस्यां। सत्यम्। षष्ठी तत्पुरुषः। अन्तिमं सिंहोर्सत्वं सिंहः ऊर्सत्वम् इव। एकक्षणं 10 निमिषाः आवश्यकं। सर्वे अत्र 10 निमिषाः। Can everybody stay 10 minutes? समापयामः। अस्तु। सिंह ऊर्सत्वं सिंहोर् तस्य अर्थं किं भवति? सिंहबलं। यस्य बलं सिंहबलम् इव अस्ति। He who has the strength of a lion, great strength like a lion. He who is strong like a lion. सिंहः ऊर्सत्वं यस्य सः तम्। अत्र उरुसत्वं पदत्रयमस्ति किल। उरुसत्वम् अत्र द्वितीया विभक्तिः अस्ति।
किल तम् इति वयम् उक्तवन्तः दिलीपस्य विषयः अस्ति द्वितीयविभक्ति सिंह उरु सत्वः तम् सिंहस्य ऊरु सिंहोरुव न सिंह ऊरु इव सिंहः इव ऊरुसत्वम् पुरुषत्वः see this is द्वितीय विभक्ति ekavachanam so simha urusattvaha so whenever we do samasa it will be in prathama vibhakti right and then we add the appropriate tat shabda so do it for simha urusattvaha सिंहः उरुसत्वः इव तम् प्रथमं उरुसत्वः इति कुर्मः उरु सत्वं यस्य सः महाबलवान so if you do the literal translation uru is mahat satvam balam so uru satvam yasya saha uru satvah no chet mahabalavan so when you do if you had a mahabalavan as the padam what would be the vigraha mahat balam yasya saha kila so if you do it that way uru satvam yasya saha uru sattvaha so he who is very strong then simhaha iva uru sattvaha he who is very strong like a lion astu simhaha iva uru sattvaha tam astu avagatam महोदय अर्थं न अर्थं विस्मयति चिन्ता कर्तुं न शक्तवती so even I struggled then I realized it has to be sattvaha the samasa has to give sattvaha and then I should add the tam then I also translated uru and sattva to words that I know mahat and balam then it clicked for me so I'm just saying so that you can use the technique some other time अस्तु महोदय झटिति प्रश्नान् पृच्छतु सुलभमेव निजगाद क्रियापदं कः निजगाद सिंहः निजगाद कीदृशः सिंहः निगृहीत धेनुः पुनः कीदृशः सिंहः विस्माययन् एवं वक्तुं शक्नुमः शत्रुप्रत्ययः यत्र आगच्छति अन्यप्रश्नापि प्रष्टुं शक्नुमः किल आम् किं कुर्वन् निजगाद विस्माययन् निजगाद तृतीय आत्म किं एकनिमिषं महोदय चिन्ता नास्ति मनुवंशकेतुं विस्मयन् सिंहोरुसत्वं दिलीपं च कया विस्माययन् मनुष्यवाचा विस्माययन् न कया निजगाद मनुष्यवाचा निजगाद कया निजगाद मनुष्यवाचा निजगाद कया विस्माययन् निजगाद मनुष्यवाचा विस्माययन् निजगाद कं विस्माययन् मनुष्यवाचा विस्माययन् कं विस्माययन् कीदृशं तम् आर्यगृह्यं तं पुनः कीदृशं तं मनुवंशकेतुं तं पुनः कीदृशं तं विस्मितं तं पुनः कीदृशं तं सिंहोरुसत्वं तं
आत्मवृत्तौ अच्छा आत्मवृत्तौ विस्मितं आम् विस्मितं तत्र कुत्र विस्मितम् आत्मवृत्तौ विस्मितं कुत्र नो चेत् कस्मिन् विस्मितम् आत्मवृत्तौ because these two are related, probably you should ask विस्मितं कीदृशं तं विस्मितं तं at the end. Use this visheshana at the end. कीदृशं तं विस्मितं तं कस्मिन् विस्मितम् आत्मवृत् कस्यां विस्मितम् आत्मवृत्तौ विस्मितम्. अस्तु अस्तु उत्तमम्. कस्मिन् न कस्याम् अहं शुद्धिं करोमि. अन्वयः सिंहः निजगाद निगृहीतधेनुः सिंहः तम् आर्यगृह्यं मनुवंशकेतुं आत्मवृत्तौ विस्मितं तं मनुष्यवाचा निजगाद विस्माययन् सिंहः तत् प्रथममेव आगच्छति. So that is normally true, but if you want to understand the meaning more clearly, in this instance, Vismayayan Nijagada, it's probably better if it goes very close to the Kriya Pada. Asyaryam Janayan Saha Uktavan. Manushya Bhashaya Uktavan. So, Vismayayan, of course, we can put it in the front as a Visheshana, but the Vakya reads better if it's put towards the closer to the Kriya Pada in this circumstance. Nigruhita Dhenuhu Simhaha Aryagruhyam Manuvamshaketum Simhorusatvam Atmavruttau Vismitam Tam Dilipam Vismayayan Manushya-vacha Nijagada. सर्वेभ्यः अवगतं वा? प्रश्नाः सन्ति वा? मङ्गलश्लोकं करोतु महोदय, अनन्तरं प्रश्नाः सन्ति चेत् सम्भाषणं कुर्मः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांति. हरि ओम श्री गुरुभ्यो नमः. हरि ओम. धन्यवादः. धन्यवादः महोदय. धन्यवादः महोदय. धन्यवादः.